श्री गुरुभ्यो नमः। कैन वी स्टार्ट डॉक्टर साहब? हाँ जी, स्वेदादि कर्म निर्मातुं वार्तिकेन्द्रः प्रयत्नतः। स्वेदादि कर्म निर्मातुं वार्तिकेन्द्रः प्रयत्नतः। स्वेदादि कर्म निर्मातुं वार्तिकेन्द्रैः प्रयत्नतः। स्वेदादि कर्म निर्मातुं वार्तिकेन्द्रैः प्रयत्नतः। यन्त्रते पारदो यस्मात् तस्माद् यन्त्रमिति स्मृतम्। यन्त्रते पारदो यस्मात् तस्माद् यन्त्रमिति स्मृतम्। यन्त्रते पारदो यस्मात् तस्माद् यन्त्रम् इति स्मृतम्। यन्त्रते पारदो यस्मात् तस्माद् यन्त्रम् इति स्मृतम्। द्रवद्रव्येण भाण्डस्य पूरितार्धोदकस्य च। द्रवद्रव्येण भाण्डस्य पूरितार्धोदकस्य च। द्रवद्रव्येण भाण्डस्य पूरितार्धोदकस्य च। द्रवद्रव्येण भाण्डस्य पूरितार्धोदकस्य च। मुखस्य उभयतो द्वारद्वयं कृत्वा प्रयत्नतः। मुखस्योभयतो द्वारद्वयं कृत्वा प्रयत्नतः। मुखस्योभयतो द्वारद्वयं कृत्वा प्रयत्नतः। मुखस्योभयतो द्वारद्वयं कृत्वा प्रयत्नतः। साम्बुस्थाली मुखाबद्धे वस्त्रे पाक्यं निवेशयेत्। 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 पिधाय पच्यते यत्र स्वेदनियन्त्रमुच्यते। पिधाय पच्यते यत्र स्वेदनियन्त्रमुच्यते। पिधाय पच्यते यत्र स्वेदनियन्त्रमुच्यते। पिधाय पच्यते यत्र स्वेदनियन्त्रमुच्यते। अष्टाङ्गुलपरिणाहम् आनाहेन दशाङ्गुलम्। अष्टाङ्गुलपरिणाहम् आनाहेन दशाङ्गुलम्। अष्टाङ्गुलपरिणाहम् आनाहेन दशाङ्गुलम्। अष्टाङ्गुलपरिणाहम् आनाहेन दशाङ्गुलम्। चतुरङ्गुलकोत्सेधं तोयाधारं गलादधः। चतुरङ्गुलकोत्सेधं तोयाधारं गलादधः। चतुरङ्गुलकोत्सेधं तोयाधारं गलादधः। चतुरङ्गुलकोत्सेधं तोयाधारं गलादधः। अधो भाण्डे मुखं तस्य भाण्डसुपरिवर्तिनः। अधो भाण्डे मुखं तस्य भाण्डसोपरिवर्तिनः। अधो भाण्डे मुखं तस्य भाण्डस्योपरिवर्तिनः। अधो भाण्डे मुखं तस्य भाण्डस्योपरिवर्तिनः। षोडशाङ्गुलविस्तीर्ण पृष्ठस्यस्ये प्रवेशयेत्। षोडशाङ्गुलविस्तीर्ण पृष्ठस्यस्ये प्रवेशयेत्। षोडशाङ्गुलविस्तीर्ण पृष्ठस्यास्य प्रवेशयेत्। षोडशाङ्गुलविस्तीर्ण पृष्ठस्यास्य प्रवेशयेत्। पार्श्वयोर्महिषीशीर चूर्णमण्डूरफाणितः।
पार्श्वयोर महिषी क्षीर चूर्ण मंडूर फाणितः। पार्श्वयोर महिषी क्षीर चूर्ण मंडूर फाणितः। पार्श्वयोर महिषी क्षीर चूर्ण मंडूर फाणितः। लिप्त्वा विशोषयेत् सन्धिं जलाधारे जलं क्षिपेत्। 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 चुल्ल्याम् आरोप्येद् यत्नात् पातनयन्त्रमुच्यते। चुल्लायामारोपयेद् यत्नात् पातनयन्त्रमुच्यते। चुल्लयाम् आरोपयेद् यत्नात् पातनायन्त्रमुच्यते। चुल्लयाम् आरोपयेद् यत्नात् पातनायन्त्रमुच्यते। अथोर्ध्वभाजने लिप्तस्थापितस्य जले सुधिः। अथोर्ध्वभाजने लिप्तस्थापितस्य जले सुधिः। अथोर्ध्वभाजने लिप्तस्थापितस्य जले सुधिः। अथोर्ध्वभाजने लिप्तस्थापितस्य जले सुधिः। दीप्तैर्वनोपलह कुर्यात् अधः पातं प्रयत्नतः। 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 क्षिपेद् रसं घटे दीर्घे नताधो नाल संयुते। क्षिपेद् रसं घटे दीर्घे नताधो नाल संयुते। क्षिपेद् रसं घटे दीर्घे नताधो नाल संयुते। क्षिपेद् रसं घटे दीर्घे नतो नताधो नाल संयुते। तन्नालं निक्षिपेदन्य घटकुक्ष्यन्तरे खलु। तन्नालं निक्षिपेदन्य घटकुक्ष्यन्तरे खलु। तन्नालं निक्षिपेदन्य घटकुक्ष्यन्तरे खलु। तन्नालं निक्षिपेदन्य घटकुक्ष्यन्तरे खलु। तत्र रुध्वा मृदा सम्यग् वदने घटयोरथ। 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 अधस्ताद रसकुम्भस्य ज्वालये तीव्र पावकम्। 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 इतरस्मिन् घटे तोयं प्रक्षिपेत् स्वादु शीतलम्। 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 तिर्यक् पातनमेतद्धि वार्तिकैरभिधीयते। तिर्यक् पातनमेतद्धि वार्तिकैरभिधीयते। तिर्यक् पातनम् एतद्धि वार्तिकैरभिधीयते। तिर्यक् पातनम् एतद्धि वार्तिकैरभिधीयते। जलपूर्णपात्रमध्ये दत्त्वा
घटघर परम सुविस्तीर्णम् जलपूर्ण पात्र मध्ये दत्वा घटघर परम सुविस्तीर्णम् जलपूर्ण पात्र मध्ये दत्वा घटखर परम सुविस्तीर्णम् जलपूर्ण पात्र मध्ये दत्वा घटखर परम सुविस्तीर्णम् तदुपरि विड मध्य गतः स्थाप्य सूतः कृतः कोष्ठ्याम् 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 लघु लोह कटोरिकया कृत पट मृत संधि लेपाच्छाद्य लघु लोह कटोरिकया कृत पट मृत संधि लेपयाच्छाद्य लघु लोह कटोरिकया कृत पट मृत संधि लेपयाच्छाद्य लघु लोह कटोरिकया कृत पट मृत संधि लेपयाच्छाद्य पूर्वोक्त घट खर पर मध्ये अंगारह खदिर कोल भव है पूर्वोक्त घट खर पर मध्ये अंगारह खदिर कोल भव पूर्वोक्त घट खर पर मध्ये अंगारह कोल खदिर कोल भव पूर्वोक्त घट खर पर मध्ये अंगारह खदिर कोल भवैः स्वेदन तो मर्दन तह कच्छप यंत्र स्थितो रसो जरति स्वेदन तो मर्दन तह कच्छप यंत्र स्थितो रसो जरति स्वेदन तो मर्दन तह कच्छप यंत्र स्थितो रसो जरति स्वेदन तो मर्दनतः कच्छप यंत्रस्थितो रसो जरति अग्निबले नैव ततो गर्भे द्रवन्ति सर्वसत्त्वानि अग्निबले नैव ततो गर्भे द्रवन्ति सर्वसत्त्वानि अग्निबले नैव ततो गर्भे द्रवन्ति सर्वसत्त्वानि अग्निबलेनेव ततो गर्भे द्रवन्ति सर्वसत्त्वानि कच्छप यन्त्रान्तर्गत मृण मृणमय पीठस्थ दीपिका संस्थः कच्छप यन्त्रान्तर्गत मृण मय पीठस्थ दीपिका संस्थः कच्छप यन्त्रान्तर्गत मृण्मय पीठस्थ दीपिका संस्थः कच्छप यन्त्रान्तर्गत मृण्मय पीठस्थ दीपिका संस्थः यस्मिन् निपतति सूतः प्रोक्तं तद्दीपिका यन्त्रम् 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 भाण्डकण्ठादधश्छिद्रे वेणुनालं विनिक्षिपेत् भाण्डकण्ठादधश्छिद्रे वेणुनालं विनिक्षिपेत् भाण्डकण्ठाद् अधश्चित्रे वेणुनालं विनिक्षिपेत् भाण्डकण्ठाद् अधश्चित्रे वेणुनालं विनिक्षिपेत् कांस्यपात्रद्वयं कृत्वा सम्पुटं जलगर्भितम् कांस्यपात्रद्वयं कृत्वा सम्पुटं जलगर्भितम् कांस्यपात्रद्वयं कृत्वा सम्पुटं जलगर्भितम् कांस्यपात्रद्वयं कृत्वा सम्पुटं जलगर्भितम्
नलिकास्यं तत्र योग्यं दृढं तच्चापि कारयेत्। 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 युक्तद्रव्यैर्विनिक्षिप्तः पूर्वं तत्र घटे रसः। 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 अग्निना तापितो नालात्तो एतस्मिन् पतत्यधः। अग्निना तापितो नालात्तो एतस्मिन् पतत्यधः। अग्निना तापितात् नालात्तु एतस्मिन् पतत्यधः। अग्निना तापितो नालात्तु एतस्मिन् पतत्यधः। यावद् उष्णं भवेत् सर्वं भाजनं तावदेव हि। यावद् उष्णं भवेत् सर्वं भाजनं तावदेव हि। यावदुष्णं भवेत् सर्वं भाजनं तावदेव हि। यावदुष्णं भवेत् सर्वं भाजनं तावदेव हि। जायते रससन्धानं डेकियन्त्रमिति मीरितम्। जायते रससन्धानं डेकियन्त्रमितीरितम्। जायते रससन्धानं डेकियन्त्रमितीरितम्। जायते रससन्धानं डेकियन्त्रमितीरितम्। लोहमूषाद्वयं कृत्वा द्वादशाङ्गुलमानतः। लोहमूषाद्वयं कृत्वा द्वादशाङ्गुलमानतः। लोहमूषाद्वयं कृत्वा द्वादशाङ्गुलमानतः। लोहमूषाद्वयं कृत्वा द्वादशाङ्गुलमानतः। ईषच्छिद्रान्वितामेकां तत्र गन्धकसंयुताम्। ईषच्छिद्रान्वितामेकां तत्र गन्धकसंयुताम्। ईषच्छिद्रान्वितामेकां तत्र गन्धकसंयुताम्। ईषच्छिद्रान्वितामेकां तत्र गन्धकसंयुताम्। मूषायां रसयुक्तायाम् अन्यसां तां प्रवेशयेत्। मूषायां रसयुक्तायाम् अन्यस्यां तां प्रवेशयेत्। मूषायां रसयुक्तायाम् अन्यस्यां तां प्रवेशयेत्। मूषायां रसयुक्तायाम् अन्यस्यां तां प्रवेशयेत्। तोयं स्यात् सूतकस्याध ऊर्ध्वधो वह्निदीपनम्। तोयं स्यात् सूतकस्याध ऊर्ध्वधो वह्निदीपनम्। तोयं स्यात् सूतकस्याध ऊर्ध्व अधो वह्निदीपनम्। तोयं स्यात् सूतकस्याध ऊर्ध्व अधो वह्निदीपनम्। रसोनकरसंभद्रे यत्नतो वस्त्रगालितम्। रसोनकरसंभद्रे यत्नतो वस्त्रगालितम्। रसोनकरसंभद्रे यत्नतो वस्त्रगालितम्। रसोनकरसंभद्रे यत्नतो वस्त्रगालितम्। दापयेत् प्रचुरं यत्नात् आप्लाव्य रसगन्धकौ। दापयेत् प्रचुरं यत्नात् आप्लाव्य रसगन्धकौ।
तापये प्रचुरं यत्नात् आप्लाप्य रसगंधको दापये प्रचुरं यत्नात् आप्लाव्य रसगंधकौ स्थालिकायां पिधायोर्ध्वं स्थालिं मन्यां दृढां कुरु स्थालिकायां पिधायोर्ध्वं स्थालिकायां पिधायोर्ध्वं स्थालिं अन्यां दृढां कुरु स्थालिकायां पिधायोर्ध्वं स्थालिम् अन्यां दृढं कुरु स्थालिकायां पिधायोर्ध्वं स्थालिम् अन्यां दृढं कुरु सन्धिं विलेपयेत् यत्नात् मृदा वस्त्रेण चैव हि सन्धिं विलेपयेत् यत्नात् मृदा वस्त्रेण चैव हि सन्धिं विलेपयेद् यत्नान् मृदा वस्त्रेण चैव हि सन्धिं विलेपयेद् यत्नान् मृदा वस्त्रेण चैव हि स्थाल्यन्तरे कपोताख्यं पुटं कर्षाग्निना सदा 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 Guruji, please start from shloka number 24. यन्त्रस्याद् करेषाग्निं दद्या तीव्राग्निमेव वा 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 यन्त्रस्य अधः करीषाग्निं दद्या तीव्राग्निमेव वा यन्त्रस्याद् एवं तु त्रिदिनं कुर्यात् ततो यन्त्रं विमोचयेत् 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 तप्तोदके तप्तचुल्यां न कुर्यात् शीतलां क्रियां तप्तोदके तप्तचुल्लायां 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 न कुर्यात् शीतलां क्रियां न तत्र क्षीयते सूतो न च गच्छति कुत्रचित् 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 अनेन च क्रमेणैव कुर्यात् गन्धकजारणम् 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 अनेन च क्रमेणैव
कुर्यात् गंधकचारणम्। I think we can stop here and we'll continue with the remaining part tomorrow. Thank you all and have a blessed day ahead. Namaste to all of you.